రోజుకో స్తోత్రం ఛానల్కి స్వాగతం సుస్వాగతం గురువారం రోజు గురుగ్రహ అనుగ్రహం కొరకు గురువరాష్టకాన్ని పటిద్దాం ఈ గురువరాష్టకాన్ని ప్రతిరోజు ఉదయాన్నే గురువరాష్టకాన్ని వింటే గురుగ్రహ దోషాలన్నీ తొలగిపోయి ఐశ్వర్యాలు లభిస్తాయి శ్రీ గురువరాష్టకం శరీరం స్వరూపం తలత్రం యశ चारुचित्रं धनं मेरुतुल्यं मनच्छेन लग्नं गुरोरङ्ग्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेताद्यिजातं मनच्छेन लग्नं गुरोरङ्ग्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किं षडङ्गाधिवेदो मुखेशास्त्रविद्या कवित्वाधिगत्यम् सुपद्यम् करोति मनच्चेन लग्नं गुरोरङ्ग्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किं विदेशेषु मान्य स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चान्या मनच्छेन लग्नं गुरोरङ्ग्रिपद्मे तथत् किं तथत् किं ततत् किं तथत् किं क्षमामण्डले पूपभूपालवृन्दे सदा सेवितं यस्य पादारवृन्दं मनच्छेन लग्नं गुरोरङ्ग्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किं यशो मे गतं दिक्षुदानाप्रताप जगद्वस्तु सर्वं करे यत्प्रसादात् मनच्छे नलत्वं गुरोरङ्ग्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किं न भोगे न योगे न वावाजिराजे मुके कान्तामुखेनैव वित्ते शुचित्तम् मनच्छेन लग्नं गुरोरङ्ग्रिपद्मे ततत् किं ततत् किं ततत् किं ततत् किं स्वरण्ये वस्वास्या गेहे न कार्ये न देहे मनोवर्तते मे त्वनर्ग्ये मनच्चे लग्नं गुरोरङ्ग्रिपद्मे दधत् किं तथत् किं तथत् किं दधत् किं गुरोरष्टकं यः पठेत् पुण्यदेहि देवोपते ब्रह्मचारी च गेहि प्लभेद्वाञ्चितात्तं पदं ब्रह्मसङ्गं गुरोरुक्तवाक्ये मनो यस्य लग्नम्